तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून्पुङ्क्ष्वराज्यम् समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रम् भव सव्यसाचिन् तस्मात् त्वम् उत्तिष्ठ यश लभस्व जित्वा शत्रुन भुंक्ष्व राज्यम समृद्धम मया एव एते निहता पूर्व एव निमित्तमात्रम भव सव्यसाचिन तस्मात्त्वमुत्तिष्ठ यशो लभस्व तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यम् समृद्धम् जित्वा शत्रून् भुङ्क्ष्व राज्यम् समृद्धम् मयैवैते निहताः पूर्वमेव मयैवैते निहताः पूर्वमेव चिन् निमित्तमात्रम् भव सव्यसाचिन् तस्मात् त्वमुत्तिष्ठ यशोलभस्व जित्वा शत्रून् मुक्ष्व राज्यं समृद्धम् तस्मात् त्वमुत्तिष्ठ यशोलभस्व जित्वा शत्रून् ैते निहताः पूर्वमेव निमित्तमात्रम् भव सभ्य मयैवैते निहताः पूर्वमेव निमित्तमात्रम् भव सभ्यसाचिन् तस्मात् त्वमुत्तिष्ठ यशो नभस्व जित्वा शत्रोन्मुक्ष्म समृद्धम् ैते निहताः पूर्वमेव निमित्तमात्रम् भवतु तससा त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्ष्व राज्यम् समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रम् भवसव्यसाचिन्